ओमानो भद्राः करेतावो जन्तु विषवतो दब्धासो अपरीता सौद्वेदा देवानो जथा सदं वृधे असन्नपरायुवो रक्षितारो दिवे दिवे देवानां भद्रासो मातृरेजो यातान् देवानागुङ्गरातिराभिनो निवर्ततां देवानाग्निसखियामुपासे धीमापायन् देवान आयो प्रतिरन्तु जीवाशे तान् पूर्वाया निवेदा उमाहे भयं भागमितरामादितिं दक्षामसरेधम् अर्जमाणं वरुणगं सोमां शिवेन सारस्वतीनः सुभगामायस्करत तन्नो बातो मायो भुब्बातु भेगजन्तन्माता पृथिवी तत्पितादियोः ततरावाणः सोमसुतो मायो भुवस्तादिश्वेनाश्रेणुतं दृषणायुवं तामीशानं जगतस्तस्थु कस्पातिं धियञ्जिन्नवमवशे हुमहे वयम् ऊखानो जथा वेदशामास्वृद रक्षिता पायुरादब्धाः स्वस्ताय स्वस्ति न इन्द्रो वृद्धशर्वाः स्वस्ति नः ऊखा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टानेमि स्वस्ति नो बृहस्पतिर्दधातु परेखादशवा मारुताः परिष्णिमातरा शुभञ्जावानो विदधे खोजगमाया अग्निर्जिह्वा मानवाः सूरचक्षासो विश्वेनु देवा अवशागमन्निह भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षाविर्जाजतराः स्थिरैरङ्गैस्तिष्ठो वा गुंसस्तानो विर्वशे माहि देवाहितन्यदायो शतमिन्नु शरदो अन्तिदेव जतरा निश्चगराजरसन्तनो नाम पुतरासो जतरा पितरो भवन्ति मानो मध्यारेरिखतायुर्गन्तोः आदितृतीयोरादितिरन्तरिक्षमादितिर्माता स पिता सा पुतराः पिशवे देवा आदितिः पञ्चजना आदितिर्जातामादितिर्जातवाम् ॐ शान्तिः शान्तिः शान्तिः।